सर्वेभ्यो नमः। समावेशात्मक शिक्षायाः कक्षाक्रमे भवतां समेषां पुनरेकवारं हार्दं स्वागतम् अभिनन्दनं च। अद्य वयं समावेशात्मक शिक्षायाः को अभिप्रायः वर्तते इति जानीमः। अपि च अस्याः शिक्षायाः विषये विविध महत्वपूर्ण संगठनानां संस्थानानां च के विचाराः सन्ति। अस्याः शिक्षायाः आधारत्वेन के बिन्दवः समायान्ति। विशिष्ट समेकित समावेशात्मक इति तिसृषु शिक्षासु को भेदः इति सर्वं वयं जानीमः। तो इदानीं प्रारम्भं कुर्मः। समावेशात्मक शिक्षायाः अभिप्रायः। अद्यतने समाजे समावेशात्मक शिक्षायाः महत्वपूर्ण अंगः वर्तते। यतोहि अस्याम् अवधारणायां समाकलनम् इति मुख्यमस्ति। समाकलनं नाम इन्क्लूजन्। छात्राणां समेषां पक्षाणां विकासार्थम् इदं समाकलनं महद् आवश्यकम् अस्ति। अस्यां संकल्पनायां व्यक्तिं परितः यानि तत्त्वानि विद्यन्ते, यथा एतानि तत्त्वानि कानि सन्ति, यथा भाषा, समाजः, धर्मः, संस्कृतिः, परिवेशः, संस्कारः, एतैः सर्वैः सह समाकलनं व्यक्तित्व विकासे महत्वपूर्ण भूमिकां निर्वहति। अपि च व्यक्तौ या चिन्तन शक्ति अस्ति, संवेदनशीलता वर्तते, समीक्षात्मक दृष्टि अस्ति, सकारात्मक अभिवृत्तिः वर्तते, एतत् सर्वं जनयति। वस्तुतः समावेशात्मक शिक्षायाः अभिप्रायः अयम् अस्ति यत् कश्चन अपि छात्रः, सामान्य छात्रः उत विशिष्ट छात्रः, विद्यालये कष्टं न प्राप्नुयात्, सौकर्यम् अनुभूयात्। अध्ययनार्थं सर्वे छात्राः अवसरान् प्राप्नुयुः। यद्यपि एते छात्राः योग्यता दृष्टि, पृष्ठभूमि दृष्टि, भाषा, लैंगिक दृष्ट्या भिन्नाः स्युः, तथापि तेषां कृते सुरक्षात्मकं सम्मानयुक्तं च वातावरणं भवेत् इति समावेशात्मक शिक्षायाः संकल्पनायां परिकल्प्यते। तो वस्तुतः इयं समावेशात्मक शिक्षा अद्यतन शिक्षायाः आवश्यकता अस्ति। अनया शिक्षया उत्तररामचरितस्य इयं पंक्तिः गुणाः पूजास्थानं गुणिषु न च लिङ्गं न च वयः इत्यस्य क्रियान्वितं स्वरूपं प्रसारयितुं प्रयासाः क्रियन्ते अपेक्ष्यन्ते च। समावेशात्मक शिक्षायाः शाब्दिकम् अर्थं पश्यामश्चेत् समावेशात्मक शब्दाय आङ्ग्लभाषायां इन्क्लूसिव् इति शब्दः प्रयुज्यते। अयं शब्दः इन्क्लूड् इति शब्दात् व्युत्पन्नो अस्ति, यस्य अर्थः वर्तते कस्यापि वस्तुनः भागं विधाय सम्पूर्णत्वेन समावेशनमिति समावेशः। अर्थात् being a part of something being embraced into the whole is the inclusion. वयं प्रायशः समाजे पश्यामः यत् सामान्य विशिष्ट बालकयोः विभेदनं प्रारम्भादेव क्रियते। विभेदनं नाम डिस्क्रिमिनेशन्, भेदभावः। न केवलं समाजे अपि तु ये अभिभावकाः सन्ति, प्रथमं तु अभिभावकाः एव, अभिभावकानां व्यवहारे एतान् बालान् प्रति हीनतामेव दरीदृश्यते। एका नकारात्मक दृष्टि वर्तते। ते तत्र अंगीकारं न कुर्वन्ति अभिभावकाः। तो समर्थ बालान् प्रति तो आशावादी दृष्टिकोणः भवति। असमर्थाः ये सन्ति तान् प्रति उदासीन दृष्टिकोणः वर्तते। तो यदा असमर्थ बालकैः सह दया, करुणा, सहानुभूति पूर्ण व्यवहारः क्रियते, तदा एते कृपा दृष्टेः पात्रं हीन भावनया ग्रस्ताः इति ते अनुभवन्ति। एतस्मात् कारणात् किं जायते? तस्मात् कारणात् एव एतादृशाः बालकाः सामान्य विद्यार्थिभिः सह सामान्य विद्यालयेषु शिक्षा ग्रहणे ते असमर्थताम् अनुभवन्ति। एतदर्थं समावेशात्मक शिक्षा एका ईदृशी व्यवस्था वर्तते यत्र सर्वेषां कृते विभेद रहिता शिक्षा परिकल्प्यते।
यया शिक्षया छात्राः क्षेत्रीय सांस्कृतिक सामाजिक राजनीतिक आर्थिक परिवेशेन से सह समावेशिताः स्युः। तो एका ईदृशी सकारात्मक परिष्कृता एव विचार व्यवस्था समावेशात्मक शिक्षायां परिकल्प्यते। समावेशात्मक शिक्षायां मुख्यधारायाः विद्यालयेषु विशिष्ट आवश्यकतां बालकानां सामान्य बालकैः सह शिक्षा ग्रहणम् इति समावेशनं तत् कथ्यते। समावेशात्मक शिक्षायाः विषये केचन विचाराः वर्तन्ते। विविध महत्वपूर्ण याः संस्थाः वर्तन्ते, संगठनानि च सन्ति, तेषां केचन विचाराः सन्ति। अत्र वयम् आदौ यूनेस्को इति अनुसारं, यूनेस्को किमस्ति? संयुक्त राष्ट्र शैक्षिक वैज्ञानिक सांस्कृतिक संगठनं। तदनुसारं समावेशात्मक शिक्षायाः का कल्पना अस्ति? समावेशात्मक शिक्षा अधिगमकर्तॄणां गुणात्मक शिक्षायाः मौलिकाधिकारे आधारिता भवति, या शैक्षिक आवश्यकतानां पूर्तिं कृत्वा जीवने समृद्धिम् आनयति। तो प्रत्येकं व्यक्तेः क्षमतायाः पूर्णविकासं समावेशात्मक शिक्षा करोति। अस्याः शिक्षायाः परमं लक्ष्यं सर्वेषां प्रकाराणां विभेदीकरणं समाप्य सामाजिक संगठनस्य पोषणं करणीयम् इति अस्ति। वस्तुतः समावेशनम् एक प्रक्रिया अस्ति, एक प्रोसेस् अस्ति, यस्यां प्रत्येकं विद्यालयः बालकानां या विविध आवश्यकताः वर्तन्ते, यथा दैहिक आवश्यकता अस्ति, संवेगात्मक आवश्यकता अस्ति, अधिगम आवश्यकताः वर्तन्ते, एतासाम् समेषाम् आवश्यकतानां पूर्त्यर्थं स्वकीयानि संसाधनानि विस्तारयति। तो समावेशित विद्यालयः एतादृशं स्थानं वर्तते यत्र प्रत्येकं बालकः विद्यालये कुटुम्बस्य सदस्यः वर्तते। He or she is like a school family member. So विद्यालये कुटुम्बस्य प्रत्येकं बालकस्य सहायतार्थं सर्वे विद्यार्थिनः सन्नद्धाः स्युः इति समावेशात्मक विद्यालये कल्पना क्रियते। मानव संसाधन विकास मंत्रालय अनुसारम् अपि समावेशात्मक शिक्षायाः को अर्थः तदस्ति यत् सर्वे अधिगन्तारः बालकाः, एते बालकाः अपि भवितुमर्हन्ति, युवानः अपि भवितुमर्हन्ति, सर्वे अधिगन्तारः बालकाः, समर्थः बालः अथवा असमर्थाः बालकाः सामान्य विद्यालयेषु, पूर्ण व्यवस्था विद्यालयेषु, सामुदायिक शिक्षा केन्द्रेषु च उपयुक्त सेवाभिः सह परस्परं मिलित्वा अधिगमे समर्थाः स्युः। मानव संसाधन विकास मंत्रालय अनुसारं समावेशात्मक शिक्षायाः अर्थे इदम् अंगीक्रियते। अग्रे पश्यामः। समावेशात्मक शिक्षायाः आधारः। समावेशात्मक शिक्षायाः आधारत्वेन केचन बिन्दवः सन्ति। अत्र आदौ अस्ति बालकानां रुचि, क्षमता, योग्यता अनुगुणं विशिष्ट कार्यक्रमाणाम् आयोजनं स्यात्। अतः सामूहिक शिक्षा अस्याः प्रक्रियायाः एकम् उत्तमं साधनम् अस्ति। तो बालकानां रुचि अतीव महत्वपूर्ण अस्ति। तेषां रुचि कस्मिन् एव क्षेत्रे अस्ति, कस्मिन् विषये अस्ति, तेषां क्षमता कुत्र अस्ति, एतत् सर्वं अवलोकनं कृत्वा एव तेषां कृते विशिष्ट कार्यक्रमाणाम् आयोजनं स्यात्। विशिष्ट शिक्षायाः विद्यालयेषु सौविध्यम् अतिरिच्य कुशल प्रशिक्षकाः अपि आवश्यकाः सन्ति, यतोहि ते बालकानाम् आवश्यकतां सन्ध्याय उचित शिक्षां प्रदद्युः इति कल्प्यते। तो सौविध्यं तु संसाधनानि तु आवश्यकानि सन्ति एव, परं कुशल प्रशिक्षकाणाम् अपि महती आवश्यकता अस्ति। ते मनोवैज्ञानिक रूपेण अपि, मनोवैज्ञानिक दृष्ट्या अपि एतेषां बालानां तत्र व्यक्तित्व विकासे ते योगदानं तदति दातुम् अर्हन्ति। तदर्थमेव कुशल प्रशिक्षकाणां प्रशिक्षणं, कुशल प्रशिक्षकाणां तत्र नियुक्ति आवश्यकी अस्ति। बालान् आत्मनिर्भरान् स्वावलम्बितान् च कर्तुं विशिष्ट शिक्षया सह व्यवसायस्य शिक्षा अपि प्रदेया। तो व्यावसायिक शिक्षा
एतेषां बालानां कृते महती आवश्यकी अस्ति। ते आत्मनिर्भराः भवितुम् अर्हन्ति, स्वजीवनं स्वावलम्बेनैव ते यापयितुम् अर्हन्ति। तदर्थम् इयं व्यावसायिक शिक्षा अपि तेषां रुचेः योग्यतायाः च अनुसारं तत्र स्यात्। अग्रे पश्यामः समावेशात्मक शिक्षायाः इतोपि केचन बिन्दवः सन्ति। आधारत्वेन सामाजिक समायोजने एते बालाः प्रायं सौकर्यं नानुभवन्ति। तो एतस्मै एतेषां सामाजिक सामञ्जस्ये विशिष्ट ध्यानं प्रदातव्यम्। तो यदा पूर्वम् अपि मया तदुक्तं यत् सौकर्यम् एतदर्थं नानुभवन्ति यतोहि अभिभावकानां दृष्टि नकारात्मकी अस्ति, समाजे अपि ते तान् प्रति हीनभावना दृष्टिः अस्ति। तो एतत् सर्वं निष्कासयितुम् अभिभावकानां कृते, समाजे ये जनाः वर्तन्ते तेषां कृते अपि प्रशिक्षणम्, अभिविन्यासकार्यक्रमः आवश्यकः तेषां दृष्टिं परिवर्तयितुं। तदा ते सामाजिक सामञ्जस्यं केवलं एतेषां पक्षे एव न, सामाजिक सामञ्जस्यं समाजे ये सामान्य जनाः सन्ति तेषां पक्षे अपि भवेत्, अभिभावकानां पक्षे अपि भवेत्। विद्यालय प्रशिक्षकाणां समय समय योग्यतानां क्षमतानां च निरीक्षणम्। इत्युक्ते ये विद्यालय प्रशिक्षकाः वर्तन्ते तेषां समय समय प्रशिक्षणम् अस्मिन्नेव क्षेत्रे आवश्यकम्। समावेशात्मक शिक्षा प्रदान समये अभिभावकानां प्रशिक्षणमपि आवश्यकं, तत् समीचीनमस्ति। अनेन प्रशिक्षणेन एते अभिभावकाः बाधित बालानां शिक्षायां स्वीयं पूर्ण सहयोगं ददति, सकारात्मकम् अभिवृद्धिमपि तद् अभिभावकेषु आगच्छति। देश समाज कल्याणाय प्रेरयन्ति च। संविधाने समेभ्यः समानाधिकारो वर्तते, अतः बाधित बाला अपि समान वातावरणे शिक्षां प्राप्तुं तत्प्रेरणीयाः। बाधित बालानां विभिन्नताः सन्ध्याय उचित विद्यालयेषु प्रवेशः स्यात्, अनेन तेषां पूर्ण ध्यानं शिक्षायां भवितुम् अर्हति। तो एते केचन बिन्दवाः वर्तन्ते समावेशात्मक शिक्षायाः आधारत्वे। इदानीम् अत्र रेखाचित्रे पश्यन्तु। अत्र एक्सक्लूजन तः वयम् इन्क्लूजन पर्यन्तं गच्छामः। अत्र किम् अस्ति, अस्माकं समाजे विशिष्ट बालानां कृते, सामान्य बालानां कृते च कीदृशी शिक्षा व्यवस्था अस्ति तत् तस्य स्वरूपम् अत्र अस्मिन् रेखाचित्रे प्रदर्शितम् अस्ति। एक्सक्लूजन इत्युक्ते बहिष्करणम् अस्ति। अत्र पश्यन्तु, वर्तुलाकारे ये बालकाः सन्ति, ये सामान्य बालक बालिकाः वर्तन्ते, तेषां कृते तु शैक्षिक व्यवस्था अस्ति, सामान्य बालानां कृते शैक्षिक व्यवस्था वर्तते। परं ये अत्र बहिर् सन्ति, ये अस्थिबाधिताः सन्ति, ये श्रवणबाधिताः, दृष्टिबाधिताः वर्तन्ते, तेषां कृते कापि तत्र समुचित शैक्षिक व्यवस्था एव नास्ति। तद् एक्सक्लूजन इति यदा समाजे एतादृशी विचारधारा आसीत्, बहिष्करणम् एतेषां बालानां भवेत्, तदा एतादृशी व्यवस्था आसीत्। पुनश्च समाजे यदा चिन्तनं जातम्, इतोपि तत्र परिष्कारः सञ्जातः, तदा सेग्रिगेशन् इति आगतः। सेग्रिगेशन् द्वितीये अत्र रेखाचित्रखण्डे पश्यन्तु, अत्र सेग्रिगेशन्, अत्र पृथक्करणं जातम्। इत्युक्ते ये सामान्य बालकाः तु सन्ति, तेषां कृते तु प्रारम्भात् एव व्यवस्था अस्ति, परम् अत्र सेग्रिगेशन् मध्ये ये विशिष्ट बालाः वर्तन्ते, तेषां कृते विशिष्ट शिक्षायाः व्यवस्था सञ्जाता। तो शिक्षा व्यवस्था तो सञ्जाता, परम् अत्र पृथक्करणम् अस्ति, यतोहि एते बालकाः अत्र एतैः सह सामान्य बालैः सह पठितुं नार्हन्ति, तेषां कृते पृथक् व्यवस्था आसीत्। पुनश्च यदा परिवर्तनं जातं, किञ्चित् इतोपि संशोधनं जातं समाजस्य विचारधारायां, तदा इंटीग्रेशन इति आगतम्। इंटीग्रेशन समेकित अपि कथ्यते, एकीकरणम् अपि कथ्यते। तो अत्र इंटीग्रेशन मध्ये किं जातम्, अत्र सामान्य विद्यालयेषु एतेषां इंटीग्रेशन, विशिष्ट बालानां इंटीग्रेशन तो जातं, परं तथापि अत्र शैक्षिक व्यवस्था पृथक् एव अस्ति एतेषां कृते। यतोहि सामान्य विद्यालये तो एते सन्ति, परं सामान्य बालैः से पठितुं न अर्हन्ति। पुनश्च यदा विचारेषु परिवर्तनं जातं, तदा इन्क्लूजन इति आगतम्। इन्क्लूजन वस्तुतः एतस्य समेकित इंटीग्रेशन इत्यस्य एव परिष्कृतं स्वरूपम् अस्ति।
अत्र का कल्पना क्रियते यतोहि ये सामान्य बालक बालिकाः सन्ति तेषां समे सर्वैः सह एतैः बालैः सह विशिष्ट बालानामपि शिक्षा स्यात्। तो अनेन किं जायते, अनेन यदा वयं समावेशात्मक शिक्षायाः कल्पनां कुर्मः तो एते बालाः, ये विशिष्ट बालाः सन्ति, ते अपि तेषामपि समाजस्य मुख्यधारायां तत्र प्रतिभागिता भवेत्। तदर्थं शैक्षिक व्यवस्थायां समावेशनं महदावश्यकम् अस्ति। यदि संविधानस्य दृष्ट्या अपि समावेशात्मक शिक्षा महत्वपूर्णा अस्ति। इदानीम् अग्रिम पश्यामः, अग्रिमेव संविधानस्य 86 संशोधनस्य अनुसारं शिक्षा एक मौलिक अधिकारः मतः, अर्थात् कश्चनपि बालकः विद्यालये जाति धर्म लिङ्गस्य आधारे प्रवेष्टुम् अर्हति। समेषां बालकानां व्यक्तिगत अधिकारो वर्तते। एतदर्थम् अत्र कथ्यते अपि एजुकेशन फॉर ऑल मीन्स ऑल, नॉट ऑलमोस्ट ऑल। अतः समावेशात्मक शिक्षायाः परिकल्पना या अस्ति तत् संविधानस्य अनुसारमेव वर्तते। तो समावेशात्मक शिक्षायाः महत्वे, समावेशात्मक शिक्षा न केवलं समेषां कृते शिक्षा अस्ति, अपितु समेषां कृते गुणवत्तापूर्ण शिक्षा इति अवधारणायाम् आधारिता अस्ति। तो अत्र क्वालिटी आवश्यकी, न तु फॉर्मेलिटी। अस्यां शिक्षायां शिक्षणाधिगम प्रक्रिया नियोजिता भवति। अत्र प्रत्येकं बालकस्य इष्टतम विकासः भवेत् इति प्रकल्प्यते। अस्तु, तो अग्रे विशिष्ट शिक्षा समेकित शिक्षा इति द्वयोः को भेदः अस्ति, तद् वयं पश्यामः। विशिष्ट शिक्षा का अस्ति, यथा इदानीं पूर्वमपि वयं यदा सेग्रिगेशन पृथक्करणं दृष्टवन्तः तत्रैव उल्लिखितम् आसीत्। विशिष्ट शिक्षा विशिष्ट सामान्य बालकेभ्यः पृथक पृथक शिक्षायाः व्यवस्थां करोति। समेकित शिक्षा इंटीग्रेशन इति अस्ति, तत्र किम् आसीत्, विशिष्ट बालकेभ्यः अपि युगपत् समेकित शिक्षा सामान्य बालकैः सह समानत्वेन च शिक्षा प्रददाति। विशिष्ट शिक्षा अत्र विभेदस्य सिद्धान्ते आधारिता अस्ति, पृथक्करणं वर्तते। समेकित शिक्षा समानतायाः सिद्धान्ते आधारिता वर्तते। तृतीयम् अस्ति विशिष्ट शिक्षां प्रदातुम् एकः पुरातनः विचारः वर्तते। परं समेकित शिक्षा किमस्ति, समेकित शिक्षा विशिष्ट शिक्षायाः नूतन प्रगतिशील स्वरूपम् अस्ति। यदा विचारेषु परिवर्तनम् आगतं, शिक्षा व्यवस्थायां कथं संशोधनं वयं कर्तुं शक्नुमः, तदाधारे नूतन प्रगतिशील स्वरूपं वर्तते समेकित शिक्षा विशिष्ट शिक्षायाः। विशिष्ट शिक्षा अपव्ययी वर्तते। अपव्ययी इत्युक्ते अत्र पृथक् भौतिक संसाधनानि अपेक्षितानि, बहूनि उपकरणानि अपेक्षितानि, धनम् अधिकम् अपेक्षितम् एतत् सर्वं कर्तुं। परं समेकित शिक्षा मितव्ययी अस्ति, अधिकं धनं न अपेक्षितम्। अत्र सामान्य विद्यालये वयं सामान्ये व्यवस्थासु एव तत् सर्वं वयं समाधातुं प्रयत्नं कुर्मः। विशिष्ट शिक्षायाः स्वरूपं चिकित्सकीयं वर्तते। समेकित शिक्षायाः आधारः मनोवैज्ञानिकः अस्ति। मनोवैज्ञानिकः इत्युक्ते छात्राणां रुचेः अनुसारं, तेषां शक्तेः अनुसारं, गतेः अनुसारम् अध्ययनम् अस्माभिः अत्र समेकित शिक्षायां क्रियते। विशिष्ट शिक्षा वस्तुतः इयं व्यवस्था दिव्यांग सामान्य बालकेषु पृथक्तां स्थापयति, ईदृशी व्यवस्था अस्ति विशिष्ट शिक्षा। परं समेकित किम् अस्ति, अस्यां व्यवस्थायां शिक्षायाम् अन्य क्षेत्रेषु च दिव्यांग सामान्य बालकाः समानत्वेन पठन्ति समेकित शिक्षायाम्। अग्रे या शिक्षाया तृतीयं स्वरूपं परिष्कृतं स्वरूपम् अस्ति, सा अस्ति समावेशात्मक शिक्षा। तो समावेशात्मक शिक्षा वस्तुतः समन्वित शिक्षायाः एवं परिष्कृतं स्वरूपं वर्तते।
अत्र इंटीग्रेशन तु अस्ति, परम इंटीग्रेशन तः वयम् इंक्लूजन पर्यन्तं गच्छामः। तो परिष्कृतम् एकं स्वरूपम् अस्ति यस्याः मुख्यम् उद्देश्यं न केवलं दिव्यांग सामान्य बालकानां युगपत् अध्ययनम् अपि च समर्थ सेवाभिः सह असमर्थ बालकानां सामान्य शिक्षण प्रणाल्यां सकारात्मक अनुकूलनं वर्तते। समावेशात्मक शिक्षा समेषां प्रकाराणां बालकानाम् आवश्यकतां ध्यात्वा समानरूपेण शिक्षायै समानावसराः देया इति कथ्यते। अस्यां शिक्षायां मन्यते यत् बाधितबालकेभ्यः न्यून प्रतिबन्धित वातावरणं स्यात्। अनेन दिव्यांगबालाः सामान्यकक्षायां सामान्यबालकैः सह उत्तमरीत्या अधिगमं कुर्वन्ति, विशिष्ट सेवां दत्त्वा विशिष्ट आवश्यकतां प्राप्तये सहायतामपि प्राप्नुवन्ति। तो निष्कर्षत्वेन इदं कथयितुं शक्नुमः यत् सौहार्दपूर्ण वातावरणे समेषां बालकानां शिक्षा एकस्मिन्नेव कक्षे स्यात् इति संकल्प्य समावेशात्मक शिक्षायाः सम्प्रत्ययः समागतः। इयं शिक्षा मानवतावादी दर्शने आधारिता अस्ति, यतो हि शिक्षा मानवस्य मूलाधिकारेषु परिगण्यते। अतः अस्यां शिक्षायां विशिष्टजनेभ्यः सामान्यविद्यालयेषु सामान्यबालकैः सह शिक्षा भवेत् इति परिकल्प्यते। धन्यवादः।